परावपुरुषनाम संवत्सरे दक्षिणायने ग्रीष्मऋतौ कर्कटकमासे कृष्णपक्षे चतुर्थ्यां सुभजितौ वासरः वासरस्तु भानुवासर युक्तायां पूर्वप्रटपदा नक्षत्र संयुक्तायां शुभनक्षत्र शुभयोग शुभकरण शुभलग्न शुभमुहूर्त एवं गुण सद्गुण सहल विशेषेण ज्येष्ठायामस्यां वर्तमानायां सुभजितौ ममोपाक्त समस्त दुरित श्रेयद्वारा श्री पार्वती परमेश्वराज्ञया पार्वती परमेश्वर प्रीत्यर्थम् अस्मिन् विराजमानस्य यजमानस्य गोत्रोद्भवाय नन्दनमहर्षिगोत्रोद्भवस्य ராசி நட்சத்திரம் சொல்லுங்க.